व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य द्वितीयपादस्य विचारः प्रचलति। अद्य सत्सु दिश द्रुह दुह युज विद भिद छिद ची नी राजा मुपसर्गेऽपि किप इति सूत्रस्य प्रथमं व्याख्यानं भवति। पूर्वं काशिकाकारः एतस्य सूत्रस्य व्याख्यानं कीदृशं विदधाति तत् वयं विचारयामः। पूर्वमेव अत्र काशिकाकारः कथयति यत् सुपि इत्यनुवर्तते। सुपि इत्यस्य अनुवर्तनं कस्मात् सूत्रात् भवति? यतोहि एतस्मिन् पादे इतः पूर्वम् एवं भूतं किमपि सूत्रं नास्ति यत्र सुप इति पदम् उपदिष्टं भवेत्। अथ च पूर्वपादेऽपि अत्र सुपि इति पदं तत्र तथा निर्दिष्टं नास्ति। अतः अत्र सुप इति पदस्य सुप्यजातो निस्ताच्छील्ये इत्यस्मात् सूत्रात् अनुकर्षणं भवति इति बोध्यम्। अत्र अनुवर्तनं नाम अनुकर्षणम्। यतोहि इतः अनन्तरम् अत्र सूत्रं वर्तते सुप्यजातो निस्ताच्छील्ये, तस्मात् सूत्रात् सुपि इति सप्तम्यन्तपदस्य अत्र अनुकर्षणं भवति इति बोध्यम्। अत्र कर्मग्रहणं तु स्पृशो नुदके क्विन् इत्यतः प्रभृति न व्याप्रियते। अर्थात् कर्मण्यनिति सूत्रात् यत्र कर्मग्रहणं यद्वर्तते उत्तरसूत्रे तस्य अनुवृत्तिर्भवति, किंतु स्पृशो नुदुके क्विन् इत्यतः प्रभृति यानि सूत्राणि सन्ति तत्र कर्म इत्यस्य संबंधः न भवति। अतः एतस्य अर्थः भवति सदादिभ्यः धातुभ्यः सुबन्ते उपपदे उपसर्गेऽपि अनुपसर्गेऽपि क्युप प्रत्ययः भवति इति सूत्रस्य तात्पर्यम् आयाति। पुनः शृण्वन्तु। सत् सु द्विष प्रभृतयः ये धातवः वर्तन्ते तेभ्यः धातुभ्यः सुबन्ते उपपदे तच्च सुबन्तं प्रथमान्तं द्वितीयान्तं तृतीयान्तं चतुर्थ पंचम्यन्तं षष्ठ्यन्तं सप्तम्यन्तं वा किं वा भवेत् इत्युक्ते अत्र किमपि सुबन्तं स्यात् तर्हि सुबन्ते उपपदे अत्र उपसर्गेऽपि अनुपसर्गेऽपि सः धातुः सोपसर्गो वा भवेत् अनुसर्गो वा भवेत्, तस्मात् किप् प्रत्ययः भवति इति एतस्य सूत्रस्य अर्थः। अत्र उपसर्गग्रहणं यद् वर्तते उपसर्गेऽपि किप् इति उपसर्गग्रहणं तत् उपसर्गग्रहणं ज्ञापनार्थं वर्तते। किं ज्ञापयति? अन्यत्र सुग्रहणे उपसर्गग्रहणं न भवति। यत् अन्यत्र अर्थात एतस्मात् सूत्रात् अन्यत्र
यत्र सुग्रहणं वर्तते उपसर्गग्रहणं वर्तते तर्हि सुग्रहणे उपसर्गग्रहणं न भवति। यथा बधः सुप् क्यप् च इति सूत्रे अत्र क्यप् प्रत्ययः भवति सुप् उपपदे, किन्तु सोपसर्गात् न भवति। सु द्विषा साहचर्यात् सूते रादादिक आदादिकस्य ग्रहणम्। अत्र द्विष इति धातुना सह सु इति यः धातुः अत्र उपदिष्टः तेन कस्य शु इत्यस्य ग्रहणं करणीयम्। शोङ् प्राणि प्रसवे वा अथवा शु इति अन्यः कश्चन। तत्र शु धातुः आदादिगणे पठितः, सः तत्र शूय अभिषवे एवं तुदादिगणे पठितः प्राणि प्रसवे अर्थे। तत्र कस्य ग्रहणम् अत्र भवेत्? अत्र सहचरिता सहचरितयोः सहचरितस्य ग्रहणम् इति रीत्या शु इत्यस्य द्विषा सह पठितत्वात् द्विषा साहचर्येण शु इत्यपि आदादिकः एव गृह्यते। सुबतेः तौदादिकस्य ग्रहणं न भवति। एवमेव तत्र युज धातु विषये अपि चिन्तनीयं वर्तते। युर्योगे युज समाधौ इति धातुद्वयं वर्तते। तर्हि कस्य युज धातुः अत्र ग्रहणं भवेत् इति कृत्वा अत्र काशिकाकारः वदति युजुर्योग युज समाधौ द्वयोरपि ग्रहणम्। एवं विद धातु विषयेपि विद धातवः त्रयः वर्तन्ते। विद ज्ञाने, विद सत्तायां, विद विचारणे। चतुर्थः अपि धातुः वर्तते विद्रिलाभे। तो चतुर्षु धातुषु विद धातुषु वर्तमानेषु कस्य विद धातुः अत्र ग्रहणं भवेत् इति कृत्वा तस्मिन् विषये काशिकाकारः व्याख्याति विद ज्ञाने, विद सत्तायां, विद विचारणे येषां त्रयाणामेव ग्रहणं भवति। विद्रिलाभे इत्यस्य ग्रहणं न भवति। न लाभार्थस्य विदेः अकारस्य विवक्षितत्वात् अकारः विवक्षितः वर्तते। एवं समेषां सूत्रे पठितानां धातूनां यानि उदाहरणानि तानि काशिकाकारेण स्वकीये व्याख्याने उपस्थापितानि। यथा सत् धातु शुचिं सीदति इति शुचिषत्, अंतरिक्षं सीदति इति अंतरिक्षसत्, उपसीदति इति उपसत्। एवं शु अंडं सौति इति अंडसूः, शतं सौति इति शतसूः, मित्रं द्वेष्टि इति मित्रदिट्, प्रद्वेष्टि इति प्रद्विट्, मित्रं द्रुह्यति इति मित्रधृक्, प्रद्रुह्यति इति प्रधृक्। एवं गो दोग्धि गाम दोग्धि इति गोधुक्, प्रदोग्धि इति प्रधुक्। एवं युज अश्वम् यजते इति अश्वयुक्, प्रयते इति प्रयुक्, वेदं वेत्ति इति वेदवित्, प्रवेत्ति इति प्रवित्। एवं ब्रह्म विन्दति। एवं अत्र एवं ब्रह्म विनत्ति इति ब्रह्मवित्, काष्ठं भिनत्ति इति काष्ठवित्, भिनत्ति इति प्रवित्, रज्जुं छिनत्ति इति रज्जुच्छित्, प्रच्छिनत्ति इति प्रच्छिद्, शत्रुं जयति इति शत्रुजित्, प्रजयति इति प्रजित्, सेनां नयति इति सेनानीः, प्रणयति इति प्रणीः, ग्राम नयति इति ग्रामणीः, अग्रे नयति इति अग्रणीः। एवं अत्र एतेषां धातूनाम् अत्र सोपसर्गस्य अनुपसर्गस्य च ग्रहणं वर्तते। तेन सर्वेभ्यः अत्र क्युप् प्रत्यये सते एतानि रूपाणि एतेषां धातूनां भवन्ति। अत्र ग्रामणीः, अग्रणीः,
अत्र ग्रामणी इत्यत्र कथं णत्वम् इति भवति। ग्रामणी इति विषये प्रश्नः। कथमत्र णत्वं? स एषां ग्रामणीः इति निपातनात्। स एषां ग्रामणीः इति यत् सूत्रं वर्तते तस्मिन् सूत्रे ग्रामणीः इत्यत्र णत्वं नकारे कृतं वर्तते, अतः निपातनत्वापि णत्वं भवति। नयते पूर्वपदा संज्ञा मगावः इति णत्वं तत्र भवति। राजते इति राट्, विराजते इति विराट्, सम्राजते इति सम्राट्। अत्र मो राजसमः क्वौ इति समः क्वौ इति मत्वं यत्र सम्राट् इति भवति, यथा सम्राट् इति स्यात्। अन्येभ्यो दृश्यते क्युप्च इति सामान्येन वक्ष्यति, तस्यैव अयं प्रपञ्चः। यद्यपि अन्योपि दृश्यते क्युप्च इतानि सूत्राणि सामान्येन सर्वेभ्यः धातुभ्यः क्युप् प्रत्ययं विदधति, तथा एतत् सूत्रस्य तथा आवश्यकता नास्ति। किन्तु स्पष्टतया व्याख्यानार्थम् एतत् सूत्रं हितं, तो तस्यैव प्रपञ्चः इत्येवं काशिककारः इदं सूत्रं व्याख्यातवान्। भाष्यकारः तस्मिन् सूत्रे किं विचारयति तावत् वदामः। भाष्यकारः अत्र एकं वार्तिकं पूर्वं कात्यायनपक्षतः प्रस्तौति। सदादिषु सुग्रहणम्, अर्थात सत्सु दिश द्रुह इत्यादि सूत्रे सुग्रहणमपि करणीयम्। तेन सदादि सुग्रहणं कर्तव्यम्। होता वेदिषत्, अतिथिर् दुरोणसत्। वेदिं सीदत् इति वेदिषत्, दुरोणं सीदत् दुरोणसत् इति उदाहरणानि अत्र दत्तानि सन्ति। अत्र दुरोण इति उपपदे सत् धातोः एवं वेदि उपपदे सत् धातोः अत्र किप् सति एतत् रूपद्वयं सिद्ध्यति। अग्रे तत्र एतस्मिन् विषये वक्ति भाष्यकारः न तर्हि इदानीम् उपसर्गेऽपीति वक्तव्यम्। अर्थात यदा सुग्रहणं क्रियते तर्हि सूत्रे उपसर्गेऽपि यत् कथनं वर्तते तर्हि उपसर्गेऽपि इत्यस्य आवश्यकता नास्ति। अत्र भाष्यकारः कथयति एवं न, उपसर्गेऽपि इत्यपि वक्तव्यं च। प्रश्नः भवति किं प्रयोजनम्? उच्यते ज्ञापकार्थम्। किं ज्ञाप्यं भवति? एतद्विषये भाष्यकारः प्रतिपादयति। एतद् ज्ञाप्यति आचार्यः, अन्यत्र सुग्रहणे उपसर्गग्रहणं न भवति। अर्थात एतत् सूत्रं विहाय यत्र सुग्रहणं वर्तते तत्र उपसर्गग्रहणं न भवितुमर्हति। यत्र च उपसर्गग्रहणं वर्तते तत्र सुग्रहणं न भवति, अन्यत्र सुग्रहणे उपसर्गग्रहणं न भवति। एतस्य ज्ञापने किं प्रयोजनं? किम् एतस्य ज्ञापने प्रयोजनं? वदासुपि अनुसर्गग्रहणं चोदितम्। वदासु क्यप्च इत्यत्र अनुसर्गग्रहणम् अत्र स्थितं भवति। तेन सोपसर्गस्य वदधातोः तत्र क्युप् प्रत्ययः न भवति। वदासुपि अनुसर्गग्रहणं चोदितं तन्न वक्तव्यं भवति। एवं विचारः अत्र समागतः भाष्ये। अग्रे तत्र सूत्रं वर्तते अदोनन्ने, अर्थात अदधातोः अत्र क्युप् प्रत्ययः भवति। तत्र अदधातोः अनन्ये, अर्थात अन्नार्थः यत्र विवक्षितः न भवति तस्मिन् विषये सुप्युपपदे अत्र विट् प्रत्ययः भवति। यथा आमम् अत्ति इति आमात्, एवं अत्र विग्रहः दत्तः वर्तते। अत्रैव क्रव्ये च इति सूत्रमपि व्याख्यातं वर्तते। क्रव्ये च इति सूत्रस्य अर्थः भवति क्रव्य शब्दे उपपदे अदधातोः विट् प्रत्ययः भवति।
अर्थात क्रव्यम अत्ति इति क्रव्याद। तो क्रव्य शब्दे उपपदे अधातोरत विट प्रत्यय भवति क्रव्यम अत्ति इति क्रव्यात्। अत्र सूत्रद्वयम् एवं रूपेण अत्र वर्तते। अत्र काशिकाकारः एतस्मिन् सूत्रविषये वदति अधो नन्नि इत्यत्र, यतोहि इतः पूर्वं यानि सूत्राणि सन्ति तत्र तेषु सूत्रेषु छन्दसि सहः वहश्च कव्य पुरुषेश युड हव्येनन्तः पादम जन खन क्रम गमो विट एतानि सूत्राणि यानि सन्ति तत्र छन्दसः इत्यस्मात् छन्दस इत्यस्य अनुवृत्तिर्भवति। तो एवं एतस्मिन् सूत्रे अदो नन्ने इत्यस्मिन् सूत्रेपि किम अनुवृत्तिर्भवति न वा छन्दसि इत्यस्य इत्यस्मिन् विषये विचारणीयम् अस्ति। काशिकाकारः कथयति छन्दसि इति निवृत्तम्। छन्दसि इत्यस्य अनुवृत्तिः अदो नन्ने इति सूत्रेण भवति। तर्हि अदधातोः अनन्ये अर्थात अन्य भिन्ने सुपि उपपदे तत्र विट् प्रत्ययः भवति, तेन आममत्ति इति आमात् इति सिद्ध्यति। अत्र एवं सस्यम् अत्ति इति सस्यात्। एवमेव क्रव्य चैत्यस्य अपि सूत्रस्य तात्पर्यम् अत्र प्रकाशितं काशिकाकारेण। क्रव्य शब्दे उपपदे अधातोः विट् प्रत्ययः भवति क्रव्यम् अत्ति इति क्रव्यात्। यद्यपि पूर्वेणैव अत्र कार्यं सिद्ध्यति, अतः अत्र पुनः किमर्थम् अत्र एतत् सूत्रम् अत्र उक्तं वर्तते एतस्मिन् विषये अत्र विचारणीयं वर्तते। तदा भाष्यकार तत्र काशिकाकारः कथयति वचनम् असरूप बाधनात्, असरूप प्रत्ययस्य बाधनार्थम् एतत् तेन अण् न भवति, अत्र विट् प्रत्ययः एव भवति। प्रश्नः भवति तर्हि कथं तर्हि क्रव्यादः कृत्त विकृत्त शब्दे उपपदे अण् तस्य प्रचोदयात् क्रव्य भावः कृत्त विकृत्त पक्व मांस भक्षः क्रव्याद उच्यते आम मांस भक्षः क्रव्यात् इति समाहितम्। अर्थात कृत्त विकृत्त शब्दे उपपदे अण् प्रत्ययः भवति, तस्य च प्रसोदरादि पाठात् अत्र क्रव्य आदेशः तत्र भवति। तेन कृत्त विकृत्त पक्व मांसं यः भक्षयति सः क्रव्यादः उच्यते। यः आम मांसम् अर्थात् अपक्व मांसं भक्षयति सः क्रव्यात् उच्यते इति तात्पर्यः। किमपि कार्यं तत्र एक क्षणं पश्यामि तावत्। क्षम्यताम्। तत्र एवं काशिकाकारेण एतस्य व्याख्यानं सूत्रद्वयस्य व्याख्यानं कृतवान्। भाष्यकारः अत्र कथयति किमर्थम् इदमुच्यते अदो नन्ने इत्येव सिद्धम्। अर्थात् क्रव्ये च इति सूत्रस्य कथनस्य आवश्यकता नास्ति। अदो नन्ने इति सूत्रेणैव तत्रापि कार्यं स्यात्। किमर्थं क्रव्ये च इति पृथक् सूत्रं कृतं वर्तते इति भाष्यकारस्य आशयः। उच्यते न सिद्ध्यति छन्दसीति वर्तते भाषार्थः अयम् आरम्भः। अदो नन्ने
अदो नन्ने इति सूत्रे छन्दसि इत्यस्य सम्बन्धः भवति। अत्र क्रव्ये च इति सूत्रं यद् वर्तते तत्र एतस्य आरम्भः भाषार्थः वर्तते, तद् भाषायामपि एतत् रूपं सिद्धेत्, एतदर्थम् अयम् आरम्भः वर्तते। भाष्यकारः एतस्मिन् विषये पुनः अपि प्रश्नम् उत्थापयति। पूर्वस्मिन् योगे छन्दोग्रहणं निवृत्तं तच्च अवश्यं निर्वर्त्यम् आमात् इत्येव अर्थम्। अर्थात् भवान् यत् कथयति यदि क्रव्ये च इति सूत्रम् एतदेव आरब्धं वर्तते, यत् अदो नन् इति सूत्रे छन्दसि इत्यस्य सम्बन्धः वर्तते, किन्तु एवं न। अदो नन् इत्यस्मिन् सूत्रे छन्दसः ग्रहणं तत्र निवृत्तं भवति, अतः तच्च अवश्यं निर्वर्त्यं वर्तते। फलतः आमात् इत्यस्य सिद्धये अदो नन्ने इति सूत्रे छन्दसि निवृत्तिः आवश्यकी वर्तते। अतः अत्र क्रव्ये च इति सूत्रं तत्र व्यर्थमेव। एतस्मिन् विषये भाष्यकारः पुनः अत्र समाददाति, अतः उत्तरं पठति। अदो नन्ने क्रव्यग्रहणं वा स्वरूप निवृत्त्यर्थम्। अदो नन्ने इति सूत्रं, क्रव्ये च इति सूत्रम् अत्र वर्तते। यत्र अत्र वासरूपो स्त्रियाम् इति सूत्रस्य प्राप्ति स्यात् न स्यात्, तेन अत्र वासरूपो स्त्रियम् इति सूत्रस्य प्राप्तौ सत्याम् अत्र क्रव्याद् इत्यत्र अण् प्रत्ययः न भवति। नित्य यतो हि असरूप प्रत्ययः, असरूप प्रत्ययः तत्र असरूप प्रत्ययः विकल्पेन बाधकः भवति, किन्तु अस्य सम्बन्धः न भवेत् वासरूपस्य इति मा भूत्, अर्थात् तस्य सम्बन्धः न स्यात्। तेन के स्यात् नित्यः बाधः स्यात्, तेन क्रव्यात् इत्येव सिद्ध्यति। क्रव्यात् इत्यत्र अण् प्रत्ययः न भवति इति उक्तं वर्तते। अतएव अत्र नागेशः अत्र कथयति एवं च क्रव्यात् इति क्रव्यादः इति असाधु एव इति बहवः। अतः क्रव्यादः इति न भवति, क्रव्यात् इत्येव भवति प्रथमा एकवचने। एवं अत्र विचारः सञ्जातः। अग्रे सूत्रं वर्तते मंत्रे श्वेत बहोक्त शश पुरोडाशो ऋण्विन्। अत्र एतस्य सूत्रस्य व्याख्यानं कुर्वन् काशिकाकारः कथयति श्वेतवः उक्थशस् पुरोडाश इत्येतेभ्यः ऋण्विन् प्रत्ययः भवति। अत्र कुत्र भवति मंत्र विषये अत्र निपातनम् अत्र उच्यते। धातुपद समुदायः निपात्यन्ते, धातुपद समुदायाः निपात्यन्ते, धातुपद समुदाय, धातुपद समुदाय अर्थात उपपद सहित यह धातु समुदायः वर्तते स निपात्यते अलाक्षणिक कार्य सिद्ध्यर्थम्। अत्र लाक्षणिक कार्यं न स्यात्, अलाक्षणिक कार्य सिद्ध्यर्थम् एतद् भवति। किन्तु प्रत्ययस्तु विधीयते, प्रत्ययस्य विधानं तु भवति। कथम् उच्यते श्वेत शब्दे कर्तृवाचिनि उपपदे वा धातुः कर्मणि कारके अत्र ण्विन् प्रत्ययः भवति। तो श्वेता एनं वहन्ति इति श्वेतवाः इन्द्रः। एवं उक्त शब्दे कर्मणि करणे वा उपपदे शंस धातोः ण्विन् प्रत्ययः भवति। तत्र नकारस्य शंस घटकस्य नकारस्य लोपस्य निपातनात् भवति। उक्थानि शंसन्ति, उक्थानि शंसति, उक्थैर्वा शंसति इति उक्थशाः यजमानः इति अत्र उक्थशाः इति शब्दः सिद्ध्यति। एवं दाश्री दाने इति धातुः वर्तते। पुरः उपपदस्य तत्र दाश्री धातोः अत्र कर्मणि अत्र प्रत्ययः भवति ऋण्विन् प्रत्ययः। अच्च दाश घटकस्य यः घटकः यः दकारः तस्य निपातनात् डकारादेशः भवति। तेन पुरो दाश्यते इति पुरोडाः
इत्युक्तं भवति। एवमेव श्वेतवहादीनां डस् पदस्य इति वक्तव्यं। श्वेतवहोभ्यां श्वेतवहोभिः पदस्य इति किं श्वेतबाहु श्वेतवाहा अत्र एतद् वार्तिकमपि अत्र व्याख्यातं वर्तते। यद् श्वेतवहादीनां डस् अपि भवति, यथा तत्र णिन् प्रत्ययः भवति तथा वस् अपि भवति एवं सम्पादितम्। वयं पश्यामस्तावत् काशिका भाष्यग्रन्थे एतस्य विचारः कीदृशः वर्तते। श्वेतवहादीनां डस् वक्तव्यः श्वेतवा इन्द्रः इति प्रथमम् एव तत्र व्याख्यानं वर्तते। अतएव वार्तिकं यत् श्वेतवः उक्तशस् पुरोडस् अत्र डस् प्रत्ययः भवति इत्यभिक्ते ऋणिन् प्रत्ययस्य बाधनार्थम् अत्र वर्तते। अग्रे उच्यते पदस्य च इति वार्तिकम्। पदस्य इति वक्तव्यम्। इह मा भू श्वेतबाहु श्वेतवाः, अर्थात् पदान्ते भवति, पदान्ते विद्यमानः यः वर्तते श्वेतवहादि पद शब्दाः वर्तन्ते तत्र डस् भवति। यत्र च पदान्ते न भवति तत्र न भवति। तथा अत्र श्वेतबाहु अत्र द्वित्व स्वरूपं वर्तते। श्वेतवाह औ इति वर्तते, अत्र डस् प्रत्ययः न भवति। श्वेतबाहु श्वेतवाह अर्थात् एकवचने भवति। किं प्रयोजनम् अत्र वर्तते? किमर्थम् अत्र डस् प्रत्ययः विधीयते, णिन् प्रत्ययः न विधीयते? पदस्य इति पदत्व संभावनायाम् इत्यर्थः। पदस्य इत्यर्थः वर्तते पदस्य विभक्तिः, अर्थात् पदस्य इत्यदन्ते पदत्व संभावनायां, तदन्ते तत्र पदत्व संभावना यदा भवेत् तदा भवति। अत्र प्रयोजनं भवति रुविधानं, र्वर्थं, रुर् यथा स्यात् क्रियते र्वर्थं निपातनम्। अत्र रुविधानम् अर्थे एतत् निपातनं कृते। श्वेतयाः अवयाः श्वेतयाः पुरोडाः आतश्च र्वर्थम्। उक्तशः शब्दस्य सामान्येन रुः सिद्धः। उक्तशः इत्यत्र सामान्य रुः सिद्धः भवति, न तस्य निपातनम् अत्र न भवति। अथवा इत्युक्ते अवश्यं तन्न वक्तव्यं भवति। प्रश्नः भवति तर्हि तस्य निपातनं न भवेत्। उच्यते अवश्यं तद् वक्तव्यं। किमर्थं? दीर्घार्थम्। अत्वसन्तश्च धातुः इत्यनेन दीर्घः यथा स्यात् एतदर्थम् अत्र वक्तव्यम्। नैतदस्ति प्रयोजनं सिद्धम् अत्र दीर्घत्वम् अत्वसन्तश्च धातुरिति। अत्र निपातनात् दीर्घविधानस्य तस्य आवश्यकता नास्ति। अत्वसन्तश्च धातुः इत्यनेन दीर्घः सिद्ध्यति। उच्यते यत्र तेन न सिद्ध्यदर्थम्। यत्र तेन अर्थात् अत्वसन्तश्च धातुः इति सूत्रेण न सिद्ध्यति तदर्थं वर्तते। क्वच तेन न सिद्ध्यति? सम्बुद्धौ तस्य प्रवृत्तिर्न भवति। हे श्वेतवाः, तदर्थम् एतद् वर्तते। न तर्हि इदानीं डस् वक्तव्यः। प्रश्नः भवति किम् अत्र हे श्वेतवाः इत्यत्र यः सम्बोधने रूपं भवता दत्तं वर्तते, तर्हि सम्बोधन विषये किं डस् प्रत्ययस्य विधानं न भवति वा णिनं प्रवाद्य? न तर्हि इदानीं डस् वक्तव्यः, अत्र डस् न वक्तव्यः। उच्यते वक्तव्यश्च। किं प्रयोजनम्? उत्वार्थम् अत्र श्वेतवहोभिः श्वेतवहोभ्याम् इत्युत्तरार्थम् डस्य कथनस्य आवश्यकता वर्तते इति एवं भूतं समाधानम् अत्र विहितम्। अग्रे सूत्रं वर्तते स्थः क च इति सूत्रं वर्तते। स्थः क च इति सूत्रस्य व्याख्यान विषये काशिकाकारः कथयति सुपि उपसर्गेपि इति संबध्यते। सुपजालिले इति सूत्रात् तत्र सुप् इत्यस्य अनुकर्षणम्। एवं सत्सु दिशद्रुः इत्यादि सूत्रात् अत्र उपसर्गेपि इत्यस्य अनुवर्तनम्। तेन अत्र स्था इत्यस्मात् धातोः सुपि पदे क प्रत्ययो भवति किप् च इति सूत्रस्य अर्थः सिद्ध्यति। प्रश्नः भवति केवल अर्थः तत्सूत्रम् किमर्थमिति उच्यते। यावतं सुपिस्थः इति कः सिद्धः एव सुपिस्थः इति सूत्रेण अत्र सुपदे स्था धातोः क प्रत्ययः सिद्धः एव
पुनः एतस्य का आवश्यकता? अपि च यदा क्युप् प्रत्ययस्य विधान विषय उच्यते तर्हि अन्येभ्योऽपि दृश्यते इति सूत्रेण क्युप् प्रत्ययोऽपि सिद्धः। फलतः अत्र क प्रत्ययस्य विधानाय क्युप् प्रत्ययस्य च विधानाय अतिरिक्ततया स्थः क च इति सूत्रस्य का आवश्यकता वर्तते इति प्रश्नः। उच्यते बाधक बाधनार्थम पुनर्वचनम। बाधक बाधनार्थम तस्य सुपिस्था इति सूत्रस्य यः बाधकः या यद् बाधकं शास्त्रं वर्तते तस्य शास्त्रस्य बाधनाय क च इति सूत्र विधानम् अत्र वर्तते। बाधकबाधन पुनर्वचनम शमि धातुः संज्ञायाम् इति प्राप्तम् अचं पाधते तेन शम तिष्ठति इति संस्थः। यदा का प्रत्यय तदा संस्था इति रूपं भवति, यदा क्युप् प्रत्ययः तदा संस्थाः इति रूपं जायते। एवं तत्र विचारः काशिका ग्रन्थे एतत् सूत्रस्य विषये विहितः। अत्रापि भाष्यकारः तथैव विचारयति किमर्थः स्थः क क्युपौ उच्येते। अत्र स्था धातोः क प्रत्यय विधानम क्युप् प्रत्यय विधानम अनेन सूत्रेण कथं क्रियते यथा च पूर्व सूत्रादेव तत्सिद्धम् आसीत्। उच्यते न क्युप् सिद्धः अन्येभ्यो दृश्यते इति। कश्च सिद्धः तो अनुसर्गे कः इति। उच्यते न सिद्ध्यते। विशेष विहितः कः सामान्य विहितं क्युपं बाधेत। विशेष विहितः तत्र कः प्रत्ययः कः वर्तते स आनुतुम सर्गे कः इति सूत्रेण विशेष विहिता अत्र वर्तते। सामान्य विहितः अत्र क्युप् प्रत्यय तर्हि क्युप् प्रत्ययं बाधेत। वासरूपेण क्युबपि भविष्यति इति उच्यते यतो हि क क्युप् प्रत्ययोः असरूपत्वं वर्तते। तो असरूप अबाध प्रत्ययः तत्र विकल्पेन बाधकः भवति, नित्यः बाधकः न भवति इति कृत्वा अत्र क प्रत्ययस्यापि सिद्धिः स्यात् क्युप् प्रत्ययस्यापि सिद्धिः स्यात्। तर्हि किमर्थमत्र एतत् सूत्रं विहितम् इति पुनः शङ्का भवति। उच्यते वासरूपेण क्युबपि भविष्यति। उच्यते इदं तर्हि संस्था संस्थाः इति रूपद्वय साधनाय एतत् सूत्रम् आवश्यकम् इत्येवं विचारः अत्र सञ्जातः। एतस्मिन् विषये भाष्यकारः समाददाति उक्तमेतत् शमि संज्ञायां धातु ग्रहणं क्रिया हेत्वादिषु टो प्रतिषेधात्। शमि संज्ञायां धातु ग्रहणं क्रिया हेत्वादिषु क्रिया धातु हेत्वादिषु टो प्रतिषेधार्थं तत्र टो प्रत्ययः क्रिया धातुः न भवति। स यथैव अच टो प्रत्ययं बाधते एवं क क्युपौपि बाधेत तर्हि क प्रत्ययः क्युप् प्रत्ययः उभौ अपि न भवतः अत्र शमि संज्ञायाम् अनेन तत्र अच् प्रत्ययेन उभयोः बाधनात् अतएव स्था कः च इति सूत्रं पृथक्तया अत्र कृतं वर्तते। एवं व्याख्यानमत्र वर्तते। अग्रे सूत्रमस्ति सुप्यजातौ णिनिस्ताच्छील्ये। सुपि इति वर्तमाने पुनः सुग्रहणं किमर्थम् इति विषये यच्चिन्तनं भवेत् ततः पूर्वं तत्र काशिका ग्रन्थे सुप्यजातौ णिस्ताच्छील्ये इति सूत्रे कीदृशः विचारः तावदुच्यते। अजातिवाचिनि सुबन्ते उपदे ताच्छील्ये गम्यमाने धातोर्णिनि प्रत्ययः भवति उष्णभोजी शीतभोजी। अजातिवाचिनि सुबन्ते अर्थात यत् सुबन्तं भवेत् उपपद रूपं तज्जातिवाची न भवेत्। तस्मिन् उपपदे ताच्छील्ये गम्यमाने तत्र यः अर्थः तस्य भवेत् तत्र ताच्छील्यं ताच्छील्यार्थः स्यात्। ताच्छील्ये गम्यमाने धातोः णिनि प्रत्ययः भवति। यथा उष्णं भुङ्क्ते इति उष्णभोजी, शीतं भुङ्क्ते इति शीतभोजी। अत्र उष्णपूर्वकात् भुजधातोः शीतपूर्वकात् भुजधातोः अत्र णिनि प्रत्यये कृते सति उष्णभोजी शीतभोजी इति सिद्ध्यति। अजातो इति किं? ब्राह्मणान् आमन्त्रयिता, ब्राह्मणान् आमन्त्रयति
इति ब्राह्मणानाम् आमन्त्रयिता आमन्त्रित एतः त्रिच प्रत्ययः ब्राह्मणानाम् अत्र षष्ठी भवति अत्र परधिकरणो कृति सूत्रेण ब्राह्मणानाम् आमन्त्रित ताच्छिल्ये इति किम् उष्णं भुङ्क्ते कदाचित् उष्ण भोजनं तस्य स्वभावः नास्ति कदाचित् भुङ्क्ते तदा अत्र न भवति सुपि इति वर्तमाने पुनः सुग्रहणम् उपसर्ग निवृत्त्यर्थम् अत्र वर्तते तेन उत्प्रतिभ्याम् आङ् सर्ते उपसंख्यानम् उत्पूर्वकात् प्रतिपूर्वकात् आङ् पूर्वकात् श्री धातोः अत्र णी प्रत्ययः भवति अन्यत्र न भवति उदासारिण्यः प्रत्यासारिण्यः साधुकारिणी च साधु पदे अपि क्री धातोः अत्र णी प्रत्ययः भवति न साधुकारी साधुदायी इत्यत्र भवति ब्रह्मणि वदः ब्रह्म पूर्वकाद् वद धातोः अपि णी प्रत्ययः भवति तेन ब्रह्मवादिनो वदन्ति इति रूपं सिद्ध्यति एवं एतस्मिन् सूत्रे विचारः काशिका ग्रन्थे कृतः वर्तते भाष्ये सुपि इति वर्तमाने पुनः सुग्रहणं किमर्थम् अत्र चिन्तनं भवति अत्र किमर्थम् अत्र सुविग्रहणं वर्तते यथा पुनः पूर्वसूत्रादेव सुपित्यस्य अनुवृत्तिः स्यात् एतस्मिन् विषये उच्यते अनुपसर्ग इत्येवं तदभूत अर्थात अनुपसर्गे इत्येवं तदभूत अनुसर्गे एव स्यात् तत्र अनुसर्गः यः तत्र धातुः तस्मात् णी प्रत्ययः भवति इत्यर्थः तस्य इदं सुप मात्रे यथा स्यात् सुप मात्रे भवति अन्यत्र न भवेत् सुप मात्रे अर्थात् यतो सुप्तेन उपसर्गस्यापि ग्रहणे भवति अनुपसर्गस्यापि ग्रहणं भवति अतः सुमात्रे इति उक्तं वर्तते सुमात्रे यथा स्यात् उदासारिण्यः प्रत्यासारिण्यः उदा सरति उदा प्रत्यासरति इति विग्रहे अत्र सुप्तेन अत्र उपसर्गमादाय अत्र णिन् प्रत्ययकृते सति ये रूपद्वयं सिद्ध्यति णिन् विधौ साधुकारिण उपसंख्यानं णिन् विधौ अत्र साधुकारिण इत्यपि एतस्यापि उपसंग अर्थात एतदपि रूपं सिद्ध्यते न साधुकारी साधुदायी इत्यपि रूपं सिद्ध्यते ब्रह्मणि वदः ब्रह्मणि उपपदे वद धातोः अपि णिनि प्रत्ययस्य उपसंख्यानं भवति तेन ब्रह्मवादिनो वदन्ति इति एतस्य तथा व्याख्यानं काशिका ग्रन्थे विहिता वर्तते अग्रे तत्र सूत्रं वर्तते भाष्ये व्रते इति व्रते इति सूत्रस्य अर्थः काशिका ग्रन्थे विहितः वर्तते व्रते इति शास्त्रतः नियमः शास्त्रेण यत्र नियमः भवति स एव व्रत पदार्थः उच्यते व्रते गम्यमाने सुबन्ते उपपदे धातोः णिनि प्रत्ययः भवति व्रतं यदा गम्यमानं स्यात् तदा व्रते गम्यमाने सुबन्ते उपपदे धातोः णिनि प्रत्ययः भवति समुदायोपाधिश्चायम् अयं समुदायोपाधि कथं समुदायोपाधित्वम् अत्र धातुपपद प्रत्यय समुदायेन व्रतं गम्यते धातुपपद प्रत्यय धातु उपपद प्रत्यय इति एतेषां यः समुदायः तेन व्रतं गम्यते यथा स्थण्डिलशायि स्थण्डिले शेते तादृशं व्रतम् अस्ति अस्य एव भूतः कश्चन जनः तस्य स्थण्डिले उपपदे शिङ् धातु अत्र णिनि प्रत्ययः भवति तेन स्थण्डिलशायि एवं यः श्राद्धे न भुङ्क्ते तस्य व्रतं वर्तते एवं भूतः सः ब्राह्मणः अश्राद्धभोजी भवति अत्रापि णिनि प्रत्ययः कामचार प्राप्तौ नियमः कामचार प्राप्तौ अत्र नियमः भवति सति शयने स्थण्डिले एव शेते नान्यत्र यदा शयनं करोति तत्क्षणे भूमौ एव शेते सति भोजने अश्राद्धमेव भुङ्क्ते न श्राद्धं भुङ्क्ते व्रते इति किम् स्थण्डिले शेते देवदत्तः अत्र बताए साम्प्रतं शेते एवं अताच्छिल्यार्थम् आरम्भः अजात्यर्थो वा एतत् सूत्रं व्रते यत् सूत्रं वर्तते अजात्यर्थः अताच्छिल्यार्थः एतस्य आरम्भः वर्तते अन्यथा तत्र पूर्वसूत्रेणैव एतस्य सिद्धिः स्यात् एतत् सूत्रं तत्र अनावश्यकमेव भवति इति एवं रूपेण काशिका ग्रन्थे प्रतिपादितं वर्तते भाष्यकारः अत्र किं प्रतिपादयति भाष्यकारः पूर्वम् अत्र
एतस्य व्रते इति सूत्रस्य उदाहरणमेव तत्र पृच्छति। किम् उदाहरणम्? उच्यते अश्राद्धभोजी। किं यो अश्राद्धं भुङ्क्ते असौ अश्राद्धभोजी। किञ्चातः यः अश्राद्धं भुङ्क्ते अर्थात् श्राद्धान्नं न भुङ्क्ते इत्यर्थः सः अश्राद्धभोजी भवति। किञ्चातः अर्थात् अनेन किम् आयातं? यद् असौ अश्राद्धं न भुङ्क्ते तदा अस्य व्रतलोपः। यदा असौ अश्राद्धं न भुङ्क्ते तदा अस्य व्रतलोपः भवति। अतः सः अश्राद्धम् अन्नमेव भुङ्क्ते इति अश्राद्धभोजी तत्र अश्राद्धभोजी इत्यस्य अर्थः भवति। तद्यथा स्थण्डिलशायी यदा स्थण्डिले न तिष्ठति तदा अस्य व्रतलोपो भवति। यदा स्थण्डिले न शेते अन्यत्र शेते तत्र पर्यङ्के वा शेते काष्ठपृष्ठ तत्र पीठे वा शेते तदा तस्य व्रतलोपः भवति इति कृत्वा स्थण्डिले शेते असौ स्थण्डिलशायी भवति। एवं तर्हि णिनि अन्तेन समासः एवं तर्हि ण्यन्तेन समासः भविष्यति। अर्थात् अश्राद्धभोजी इत्यत्र स्थण्डिलशायी इत्यत्र अत्र उपपद्मति इति सूत्रेण अत्र समासः स्यात्। एवं तर्हि ण्यन्तेन समासः भविष्यति। न श्राद्धभोजी इति अश्राद्धभोजी एवमपि स्यात्। श्राद्धं न भुङ्क्ते श्राद्धं भुङ्क्ते इति श्राद्धभोजी न श्राद्धभोजी श्राद्धभोजी एवमपि भवितुमर्हति। उच्यते नैवं शक्यं स्वरे हि दोषः स्यात्। अत्र स्वरे दोषः स्यात्। अश्राद्धभोजी इत्येवं स्वरः प्रसज्येत्। अर्थात् यदा अश्राद्धं भुङ्क्ते इति श्राद्ध अत्र प्रत्ययस्वरेण अत्र अन्तोदात्तः स्यात्। यदा अत्र अश्राद्धभोजी इति अश्राद्धभोजी इति उच्यते चेत् तर्हि अत्र भिन्न। यतोहि अत्र यदा कृदन्तः अयम् अश्राद्धभोजी इति शब्दः स्यात् तर्हि कृदुत्तरपदप्रत्यये स्वरः इति अन्तोदात्तः स्यात्। अन्तोदात्तः स्वरत्वेन अव्ययपूर्वपदप्रत्यये स्वरतेन आद्युदात्तं पदम् अश्राद्धभोजी इति स्यात्। यदा समासः क्रियते कृत प्रत्यये कृते सति अत्र अन्तोदात्तं स्यात् इति अयम् अत्र स्वरभेदः। अग्रे तत्र विचारः भवति। एवं तर्हि नय एव अयं भुजि प्रतिषेधवाचिनः श्राद्ध शब्देन असमर्थ समासः न भोजी श्राद्धस्य इति श्राद्धभोजी एवं तत्र समासः स्यात्। तदा उच्यते स तर्हि असमर्थ समासः वक्तव्यः। तत्र समर्थः स्यात्। तो असमर्थ समासः स्वीकारोऽपि दोष एव। यद्यपि वक्तव्यः अथ वै तर्हि बहूनि प्रयोजनानि कानि असूर्यं पश्यानि मुखानि अपुनर्गया श्लोका श्राद्धभोजी ब्राह्मणः एवं भूताः प्रयोगाः भवितुमर्हन्ति तथा वक्तुं शक्यते। किन्तु अनया रीत्या अत्र पूर्वोक्तं यत् समाधानं तदेव वरम् इति भाष्यदृष्ट्या तत्र विचारः भवितुमर्हति। अग्रे सूत्रम् वर्तते आत्ममाने खश्च। आत्माने खश्च इति सूत्रविषये तावत् काशिकाकारः वदति यत् आत्मनः मननम् आत्ममानः। आत्मनः मननम् आत्ममानः। अत्र आत्मन शब्दे उपपदे मन धातोः अत्र ख प्रत्ययः भवति। आत्मनः मनन अतएव आत्ममानः आत्ममानः इति शब्दः। आत्मनः मननं ध्यान तत्र विचारः इति आत्ममानः। आत्माने वर्तमानात् मन्यते सुपि पदे स्वर तत्र खश प्रत्ययः भवति। तो आत्माने वर्तमानात् मन्य धातोः। आत्माने अर्थे वर्तमानात् मन्य धातोः सुपि उपपदे खश प्रत्ययः भवति। अत्र यतो हि खश्च इति चकारो युक्तः वर्तते। चकारात् णिनि प्रत्ययो भवति। यदा प्रत्ययार्थः कर्ता आत्मानमेव दर्शनीयत्वादिना धर्मेण युक्तं मन्यते तदा अयमिति।
यदा प्रत्ययार्थः कर्ता आत्मानमेव दर्शनीयत्वादिना धर्मेण युक्तं मन्यते तदा अयं विधि भवति यदा आत्मानं दर्शनीयं मन्यते। अत्र आत्मानं मननम् अत्र वर्तते, आत्मनः मननम् अत्र वर्तते इति कृत्वा दर्शनीय इति उपपदे मन धातुः अत्र खष् प्रत्ययः भवति। षित्वात् अत्र तत्र षण् प्रत्ययः तेन दीव तत्र मुमावगमः तेन दर्शनीयं मन्यः इति भवति। यदा च णिनि प्रत्ययः तद् दर्शनीयमानि इति भवति। एवमेव आत्मानं पंडितं मन्यते इति पंडितं मन्यः पंडितमानि इति रूपद्वयं सिद्ध्यति। आत्मानि इति किं? दर्शनीयमानि देवदत्तः, देवदत्तो यज्ञदत्तस्य। अत्र दर्शनीयमानि देवदत्तः यज्ञदत्तस्य। तत्र आत्मानं तत्र दर्शनीयं मन्यते, अन्यं दर्शनीयं मन्यते इति वर्तते। अतः सर्वकालिकी विधयः वेदितव्याः, सर्वकालिकाः विधयः वेदितव्याः। एते विधयः सर्वकालिकाः सन्ति, सर्वेषु कालेषु भवन्ति। एते ये पूर्वोक्ताः विधयः सन्ति अत्र ते वर्तमान काले भी भवन्ति, भूतकाले भी भवन्ति, भविष्यत्काले भी भवन्ति इति एवं रूपेण अत्र प्रतिपादितम्। यतो हि अग्रे भूते इति सूत्रस्य अधिकारः भवति इति कृत्वा एतादृशः विचारः अनेन कृतः वर्तते। भाष्यग्रन्थे तावत् तादृशः विचारः आयाति। आत्मग्रहणं किमर्थम् एतस्मिन् सूत्रे वर्तते। उच्यते परमानि मा भूत्, यः परम दर्शनीयं मन्यते तत्र न भवेत् इत्यर्थः। क्रियमाणेऽपि आत्मग्रहणे परमानेऽपि प्राप्नोति। किं कारणम्? आत्मनः इति इयं कर्तरि षष्ठी वर्तते। मानः इति अकारः भावे वर्तते। अकारः नाम तत्र घञ् प्रत्ययः, तत्र अकार तत्र भावे वर्तते, भावे अर्थे। स यद्येव आत्मानं मन्यते अथापि परम् आत्मन एव असौ मानः भवति। तत्र आत्मनः मननं भवति, परस्य वा मननं भवति, आत्मनः एव असौ मानः भवति। नैष दोषः उच्यते। आत्मन इति इयं कर्मणि षष्ठी वर्तते। कथं? कर्ति कर्मणो कृति इति सूत्रेण, न तु अत्र शेषे षष्ठी वर्तते, कर्तरि षष्ठी वर्तते। आत्मन इति इयं कर्तरि षष्ठी। मान इत्यकारः भावे इति स यद्येवम् आत्मानं मन्यते अथापि परमामिति। आत्मान एव असौ मानः भवति। उच्यते नैष आत्मनः इति कर्म कर्तरि षष्ठी नास्ति, कर्मणि षष्ठी वर्तते, कर्ति कर्मणो कृति इति सूत्रे। नानु च कर्तरि अपि वै तेनैव विधीयते। कर्तरि षष्ठी कर्ति कर्मणो कृति इति, कर्मणि कर्ति कर्मणो कृति इति। तेन कर्तरि वा भवतु कर्मणि इति वा भवतु कर्ति कर्मणो इति सूत्रेण तत्र षष्ठी भविष्यति। तत्र कुत एतत् कर्मणि भविष्यति न पुनः कर्तरि उच्यते। एवं तर्हि कर्म कर्तरि कर्म कर्तरि खस् च इति वक्तव्यम्। अत्र खस् प्रत्ययः कर्म कर्तरि भवति। प्रश्नः भवति तर्हि वक्तव्यं वा? तत्तर्हि वक्तव्यम्। उच्यते न वक्तव्यम्। आत्मानः इति इयं कर्मणि षष्ठी। कथं कर्तरि कर्मणो इति? ननु चोक्तं कर्तरि अपि तेनैव विधीयेते। तत्र कुतः एतत् कर्मणि भविष्यत् न पुनः कर्तरि? कथम् एतस्य निर्णयः स्यात् यत्र आत्मनः मननम् आत्ममननमानः अत्र यः आत्मनः इत्यतः षष्ठी वर्तते सा कर्तरि षष्ठी वा कर्मणि षष्ठी वा वर्तते। अत्र किं प्रमाणं भवति इत्यस्य विषये चिन्तनम्। उच्यते एवं तर्हि आत्मग्रहण सामर्थ्यात् कर्मणि विज्ञास्यते। आत्मग्रहणं यद् वर्तते तेन आत्मग्रहण सामर्थ्यात् कर्मणि विज्ञास्यते। कर्मणि एव षष्ठी वर्तते। एवमपि कर्म कर्तृग्रहणं कर्तव्यम्। उच्यते अत्रापि तर्हि कर्मग्रहणं या कर्तृग्रहणं करणीयं वा। कर्मापदिष्टो यज्ञ यथा स्यात् श्यन् मा भूत्। कर्मापदिष्टः सति तत्र यज्ञ भवति, कर्तरि तत्र कर्मणि तत्र श्यन् भवति। अतः मन्यते इत्यत्र कस्यात्र विशेषः यको वा शनो वा यज्ञ वा भवेत् शन् वा भवेत् रूपस्वरूपं तु तादृशमेव स्यात्। तर्हि कः दोषः? उच्यते यदि सत्यन्तोदात्तत्वेन भवितव्यं शनि च
आद्युदात्त नहीं। यदा यक् प्रत्यय भवति तर्हि अन्तोदात्तः स्यात् पंडितं मन्ये, शन प्रत्यय स्यात् तर्हि आद्युदात्तः स्यात् इत्ययं दोषः। उच्यते शनि अपि सति अन्तोदात्तेनैव भवितव्यम्, अर्थात् शन प्रत्ययेपि तत्र अन्तोदात्तः एव स्यात्। कथं? खश स्वरः शन स्वरं बाधिष्यते, यः खश स्वरः वर्तते सः शन स्वरं संस्वरः बाधकः भविष्यति। सतिशिष्टत्वात् इति शन स्वरः प्राप्नोति, यदा सतिशिष्टो हि शन प्रत्ययः पश्चात् भवति तर्हि श्रेष्ठः शन स्वरः प्राप्नोति। उच्यते आचार प्रवृत्तिर् ज्ञाप्यते सतिशिष्टोऽपि विकरण स्वरः सार्वधातुक स्वरं न बाधते। एवं यदयं तासेः परस्य लसार्धातुकस्य अनुदात्तत्वं शास्ति, यत् लसार्धातुकम् अनुदात्तम् इत्यत्र यत्र अनुदात्तं स्यात् तेन ज्ञायते यत् विकरणस्वरः सार्वधातुक स्वरं न बाधते। लसार्धातुक एव एतद् ज्ञापकं भवति, लसार्धातुक इति सूत्रमेव एतस्य ज्ञापकं भवति। नेत्याः उच्यते अविशेषेण ज्ञापकम् आत्मा, सामान्य यत्र ज्ञापकं भवति सार्वधातुक मात्र विषये एतद् ज्ञापनं वर्तते। एवं अत्र एतस्य सूत्रस्य विचारः अपि सम्पद्यते। साम्प्रतं समयः जातः, अतः अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।